निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे श्रीलक्ष्मीवल्लभारम्भां मुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् ओं भूः ओं भवः ओं स्वः ओं महः ओं जनः ओं तपः ओं सत्योन्नत्सवितर्वरेण्यं भर्गोदेवस्य धीमहि धियो जनः प्रचोदयात् ओमापो ज्योतिरसमृतं ब्रह्मभूद्भवस्वरं शुभाभ्यां शुभे शोभनेऽभ्युदये मुहूर्ते श्रीमहाविष्णुराज्ञया प्रवर्तमानस्य द्विब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वरमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे दक्षिणोद्भागे श्रीवेङ्कटाचलस्य उत्तरदिग्भागे श्रीहोबलगरुडाचलस्य पूर्वदिग्भागे श्रीरङ्गास्य उत्तरदेशे कृष्णाकावेर्योर्मध्यदेशे भगवदालये भगवद्भागवताचार्यचरणसन्निधौ स्मृतवर्तमानेन व्यावहारिकचान्द्रमाणेन प्रभुवादिष्टसंवत्सराणां मध्ये स्वस्य श्री विश्वावसनाम संवत्सरे उत्तरायणे शिशिरऋतौ माघमासे कृष्णपक्षेमायां वासरः वासरस्तु भौमवासरयुक्तायां शुभनक्षत्रशुभयोग शुभकर्णे विशेषणविशिष्टायामस्यां शुभतिथौस्य देवदेवस्य भगवतो नारायणस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीपुरेपुरुषोत्तमस्य एतदो श्रीगिरिक्षेत्रवासिनः श्रीभुवनलीलासमेर श्री श्रीनिवासस्वामिनः प्रीत्यर्थमस्तिमान् हेदमानस्य त्रिसुगोत्रोद्भवस्य झान्सीराणीनाम्न्याः सह कुटुम्बस्य त्रिसुगोत्रोद्भवस्य वेङ्कटसुशीलादेवीनाम्न्याः सह कुटुम्बस्य त्रिसुगोत्रोद्भवस्य लक्ष्मीकुमारीनाम्न्याः सह कुटुम्बस्य गौतमसुगोत्रोद्भवस्य वेङ्कटरामकृष्णारावणामधेयस्य धर्मपत्नी इन्दिरादेवीनाम्न्याः सह कुटुम्बस्य त्रिसुगोत्रोद्भवस्य वेङ्कटेश्वररावनामधेयस्य सह कुटुम्बस्य त्रिसुगोत्रोद्भवस्य श्रीनिवासचरणराजीवनामधेयस्य धर्मपत्नी श्रीलतानाम्न्याः सह कुटुम्बस्य त्रिसुगोत्रोद्भवस्य श्रीशङ्करशर्मानामधेयस्य धर्मपत्नी कमलादेवीनाम्न्याः सह कुटुम्बस्य त्रिसुगोत्रोद्भवस्य फणिकुमारशर्मानामधेयस्य धर्मपत्नी मधुशालिनीनाम्न्याः सह कुटुम्बस्य त्रिसुगोत्रोद्भवस्य राजलक्ष्मीनाम्न्याः सह कुटुम्बस्य त्रिसुगोत्रोद्भवस्य कुमारात्रेयनामधेयस्य धर्मपत्नी शुभहिमबिन्दूनाम्न्याः सह कुटुम्बस्य पराशरगोत्रोद्भवस्य कृष्णकिशोरनामधेयस्य धर्मपत्नी रम्यप्रणीतानाम्न्याः सह कुटुम्बस्य भारद्वाजसुगोत्रोद्भवस्य श्रीकरनामधेयस्य धर्मपत्नी मानसानाम्न्याः सह कुटुम्बस्य भारद्वाजसुगोत्रोद्भवस्य श्रीरामनामधेयस्य धर्मपत्नी अनुराधानाम्न्याः सह कुटुम्बस्य काश्यपसुगोत्रोद्भवस्य मायालक्ष्मीनाम्न्याः सह कुटुम्बस्य काश्यपसुगोत्रोद्भवस्य शिवप्रसादनामधेयस्य धर्मपत्नी श्रीवल्लीनाम्न्याः सह कुटुम्बस्य यवानगोत्रोद्भवस्य वेङ्कटरमेशनामधेयस्य धर्मपत्नी श्रीदेवीनाम्न्याः सह कुटुम्बस्य वसिष्ठगोत्रोद्भवस्य शरच्चन्द्रनामधेयस्य धर्मपत्नी निहितानाम्न्याः सह कुटुम्बस्य वनट्लगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य धर्मपत्नी सुब्रह्मण्येश्वरीनाम्न्याः सह कुटुम्बस्य कुलकुलगोत्रोद्भवस्य पट्टाभिनामधेयस्य धर्मपत्नी पद्मानाम्न्याः सह कुटुम्बस्य विष्णुगोत्रोद्भवस्य अरुणप्रकाशनामधेयस्य धर्मपत्नी सुनीतानाम्न्याः सह कुटुम्बस्य पुष्पालगोत्रोद्भवस्य आदिशिवप्रसादनामधेयस्य धर्मपत्नी सत्यवाणीनाम्न्याः सह कुटुम्बस्य नवनन्दलगोत्रोद्भवस्य अञ्जनाप्रियानाम्न्याः सह कुटुम्बस्य विष्णुगोत्रोद्भवस्य ललितम्मानाम्न्याः सह कुटुम्बस्य पशुपतिरेणगोत्रोद्भवस्य मालकोण्डय्यनामधेयस्य धर्मपत्नी अञ्जम्मानाम्न्याः सह कुटुम्बस्य पमडिपल्लगोत्रोद्भवस्य निरञ्जनकुमारनामधेयस्य धर्मपत्नी वेङ्कटदुर्गानाम्न्याः सह कुटुम्बस्य पुनकशलगोत्रोद्भवस्य उषाराणीनाम्न्याः सह कुटुम्बस्य श्रीशैलगोत्रोद्भवस्य शारदानाम्न्याः सह कुटुम्बस्य वेट्टिनोलगोत्रोद्भवस्य नरेन्द्ररेड्डिनामधेयस्य धर्मपत्नी स्वप्नानाम्न्याः सह कुटुम्बस्य सुबान्धवस्य सपरिवारस्य क्षेमस्थैर्यधैर्यविद्युदयाभयायरारोग्यैश्वर्याभिवृद्धिरथं मेतरो श्रीगिरिक्षेत्रवासिनः श्रीभुवनलीलासमेर श्री श्रीनिवासस्वामिनः रज्जुबालारविन्दे गोक्षेत्रे